शिवाय गौरे च नमः परमकारणम् जगत्सृष्टिस्थितिध्वंसकारिणौ वन्दे द्वयम् कैलासशिखरारूढं देवं चन्द्रशेखरम् तस्याङ्कसंस्थितां देवीं पार्वतीं प्रणमाम्यहम्। शम्भुशान्त सदा योगी गिरिजा प्रेमरूपिणी तयोः सङ्गेन लोकोऽयं पूर्णानन्दं प्रपद्यते। त्रिनेत्रं चन्द्रमौलिं च नागयज्ञोपवीतिनं पार्वतीं कमलां देवीं वन्देऽहं भक्तवत्सलाम्। वृषारूढं महादेवं सिंहवाहं शिवप्रियम् उभौ दिव्यौ नमस्यामि संसारभयनाशनम्। उमामहेश्वरौ वन्दे सर्वसिद्धिप्रदायकौ भक्तानां तामदौ नित्यं मोक्षद्वारप्रकाशकौ। अर्धनारीश्वरं रूपं यत्रैकत्वं प्रतीयते तत्त्वमस्यादिवाक्यार्थं तं वन्दे परमेश्वरम्। नीलकण्ठं दयासिन्धुं पार्वतीं करुणामयीं भक्ताभीष्टप्रदौ नित्यं नमामि शिवशक्तिकौ। हरः शक्त्यायुतो नित्यं सृष्टिकारणमुच्यते। शक्तिहीनः शिवो नास्तीति सत्यं सनातनम्। गिरिराजतनूजान्तां शिवं विश्वेश्वरं विभुं वन्दे भक्तार्तिभन्त्रारो कृपालो लोकनायकौ। भवानी शङ्करौ वन्दे शुद्धभक्तिस्वरूपिणौ ययोः स्मरणमात्रेण दुःखक्षयः प्रजायते। शङ्करः सर्वदेवानां देवो देवाधिदैवतः पार्वती सर्वमातास्ति तयोः शरणमाश्रये। इति स्तुत्वा महादेवं पार्वतीं भक्तवत्सलं लभते परमां भक्तिं मोक्षं च नात्र संशयः। नमः शिवाय गौरे च नमः परमकारणम् जगत्सृष्टिस्थितिध्वंसकारिणौ वन्दे द्वयम् कैलासशिखरारूढं देवं चन्द्रशेखरम् तस्याङ्कसंस्थितां देवीं पार्वतीं प्रणमाम्यहम्। शम्भुशान्त सदा योगी गिरिजा प्रेमरूपिणी तयोः सङ्गेन लोकोऽयं पूर्णानन्दं प्रपद्यते। त्रिनेत्रं चन्द्रमौलिं च
वृषारूढं महादेवं सिंहवाहं शिवप्रियम् उभौ दिव्यौ नमस्यामि संसारभयनाशनम् उमामहेश्वरौ वन्दे सर्वसिद्धिप्रदायकौ भक्तानां तामदौ नित्यं मोक्षद्वारप्रकाशकौ अर्धनारीश्वरं रूपं यत्रैकत्वं प्रतीयते तत्त्वमस्यादिवाक्यार्थं तं वन्दे परमेश्वरम् नीलकण्ठं दयासिन्धुं पार्वतीं करुणामयीं भक्ताभीष्टप्रदौ नित्यं नमामि शिवशक्तिकौ हरः शक्त्यायुतो नित्यं सृष्टिकारणमुच्यते शक्तिहीनः शिवो नास्तीति सत्यं सनातनम् गिरिराजतनूजान्तां शिवं विश्वेश्वरं विभुं वन्दे भक्तार्तिहन्त्रारो कृपालु लोकनायकौ भवानी शङ्करौ वन्दे श्रद्धाभक्तिस्वरूपिणौ ययोः स्मरणमात्रेण दुःखक्षयः प्रजायते शङ्करः सर्वदेवानां देवो देवाधिदैवतः पार्वती सर्वमातास्ति तयोः शरणमाश्रये इति स्तुत्वा महादेवं पार्वतीं भक्तवत्सलं लभते परमां भक्तिं मोक्षं च नात्र संशयः नमः शिवाय गौरे च नमः परमकारणम् जगत्सृष्टिस्थितिध्वंसकारिणौ वन्दे द्वयम् कैलासशिखरारूढं देवं चन्द्रशेखरम् तस्याङ्कसंस्थितां देवीं पार्वतीं प्रणमाम्यहम् शम्भुशान्त सदा योगी गिरिजा प्रेमरूपिणी तयोः सङ्गेन लोकोऽयं पूर्णानन्दं प्रपद्यते त्रिनेत्रं चन्द्रमौलिं च नागयज्ञोपवीतिनम् पार्वतीं कमलां देवीं वन्देऽहं भक्तवत्सलाम् वृषारूढं महादेवं सिंहवाहं शिवप्रियम् उभौ दिव्यौ नमस्यामि संसारभयनाशनम् उमामहेश्वरौ वन्दे सर्वसिद्धिप्रदायकौ भक्तानां तामदौ नित्यं मोक्षद्वारप्रकाशकौ अर्धनारीश्वरं रूपं यत्रैकत्वं प्रतीयते
सृष्टिकारणमुच्यते शक्तिहीन शिवो नास्तीति सत्यं सनातनम् गिरिराजतनुजान्तां शिवं विश्वेश्वरं विभुं वन्दे भक्तार्तिभन्त्रारो कृपालु लोकनायकौ भवानी शङ्करो वन्दे श्रद्धाभक्तिस्वरूपिणौ ययोः स्मरणमात्रेण दुःखक्षयः प्रजायते शङ्करः सर्वदेवानां देवो देवाधिदैवतः पार्वती सर्वमातास्ति तयोः शरणमाश्रये इति स्तुत्वा महादेवं पार्वतीं भक्तवत्सलं लभते परमां भक्तिं मोक्षं च नात्र संशयः।